गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीर्नाम वित्रयवतु। गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। श्रीसुप् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। ताम आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीमा आर्देवीर्जुषताम् कांसोऽस्मितां हिरण्यप्राकारामाद्धां तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह। प्रातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं दधातु मे। क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम्। अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात्। गन्धद्वारान् धुराधर्षान् नित्यपुष्टाकरेषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममाकूतिं वाचः सत्यमशीमहि। पशूनां रूपमन्नस्य मयि श्रीश्रयथां यशः। कर्दमेन प्रजा भूता मयि सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपसृजन्तः स्निग्धानि चक्लीतवस मे गृहे। निज देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह। तां म आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो धास्योऽश्वान् विन्देयं पुरुषानहम्। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। श्रिये जातश्रिय आनिर्याय श्रियं वयो जनितृभ्यो दधातु। श्रियं वसा आना अमृतत्वमायन् भजन्ति सद्यः सविता विदध्यूने। श्रियं ये वैनं तच्छ्रियमा दधाति। सन्ततमृचा वृषट्कृत्यं वषट्कृत्यं सन्ततं सन्दीयते प्रजया पशुभिः। य एवं वेद। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि। तन्नो लक्ष्मीः प्रचोदयात्। श्रीर्वर्चस्यमायुष्यमारोग्यमाविधाच्छोभामानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसं वत्सरं दीर्घमायुः। ॐ शान्तिः शान्तिः शान्तिः। लघुन्यासः। गीता जी। Hariom G. ரெடியா சொல்லலாமா? சொல்லலாம் ஜி. எல்லா இடத்துலயும் பேஜ். अथात्मानं शिवात्मानं। अथात्मानं शिवात्मानं। अथात्मानं शिवात्मानं। श्रीरुद्रं श्रीरुद्ररूपं ध्यायेत्। श्रीरुद्ररूपं ध्यायेत्। श्रीरुद्ररूपं ध्यायेत्। अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। अथात्मानं शिवात्मानं श्रीरुद्ररूपं ध्यायेत्। शुद्धस्फटिकसङ्काशं। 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 त्रिनेत्रं पञ्चवक्त्रकं वक्त्रकं। त्रिनेत्रं पञ्चवक्त्रकं। त्रिनेत्रं पञ्चवक्त्रकं। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं। शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं। गङ्गाधरं दशभुजं। गङ्गाधरं दशभुजं। गङ्गाधरं दशभुजं। सर्वाभरणभूषितं। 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 गङ्गाधरं दशभुजं सर्वाभरणभूषितं। गङ्गाधरं दशभुजं सर्वाभरणभूषितं। गङ्गाधरं दशभुजं सर्वाभरणभूषितं। नीलग्रीवं शशाङ्काङ्गं। नीलग्रीवं शशाङ्काङ्गं। नीलग्रीवं शशाङ्काङ्गं। नागयज्ञोपवीतिनं। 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 व्याघ्रचर्मोत्तरीयं च। व्याघ्रचर्मोत्तरीयं च। व्याघ्रचर्मोत्तरीयं च। वरेण्यमभयप्रदं। वरेण्यभयप्रदं। वरेण्यभयप्रदं। वरेण्यं वरेण्यमभयप्रदं। वरेण्यम् अभयप्रदं। वरेण्यम् अभयप्रदं। हरिशंकर जी। कमण्डलवक्षसूत्राणां। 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 हारिणं शूलपाणिनं। दारिणं शूलपाणिनं। दारिणं शूलपाणिनं। कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनम्। कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनम्। कमण्डलवक्षसूत्राणां धारिणं कमण्डलवक्षसूत्राणां कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनम्। कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनम्। ज्वलन्तं पिङ्गलजटा। ज्वलन्तं पिङ्गलजटा। ज्वलन्तं पिङ्गलजटा जटा। शिखामुद्योतधारिणम्। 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 ज्वलन्तं पिङ्गलजटा शिखामुद्योतधारिणम्। ज्वलन्तं पिङ्गलजटा शिखामुद्योतधारिणम्। ज्वलन्तं पिङ्गलजटा जटा शिखामुद्योतधारिणम्। वृषस्कन्धसमारूढम्। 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 उमादेहार्धधारिणम्। उमादेहार्थधारिणम्। उमादेहार्थधारिणम्। वृषस्कन्धसमारूढम् उमादेहार्धधारिणम्। वृषस्कन्धसमारूढम् उमादेहार्थधारिणम्। वृषस्कन्धसमारूढम् उमादेहार्थधारिणम्। अमृतेनाप्लुतं शान्तम्। अमृतेनाप्लुतं शान्तम्। अमृतेनाप्लुतं शान्तम्। दिव्यभोगसमन्वितम्। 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 अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितम्। अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितम्। अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितम्। कोलपंजी। दिग्देवता समायुक्तम्। दिग्देवता समायुक्तम्। दिग्देवता समायुक्तम्। सुरासुरनमस्कृतम्। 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 दिग्देवता समायुक्तं सुरासुरनमस्कृतम्। दिग्देवता समायुक्तं सुरासुरनमस्कृतम्। दिग्देवता समायुक्तं सुरासुरनमस्कृतम्। नित्यं च शाश्वतं शुद्धं। नित्यं च सात्वतं सुप्तं। नित्यं च शाश्वतं सुप्तं। नित्यं च शाश्वतं शुद्धं। नित्यं च शाश्वतं सुप्तं। नित्यं च शाश्वतं सुप्तं। नित्यं च शाश्वतं शुद्धं। नित्यं च शाश्वतं सुप्तं। नित्यं च शाश्वतं सुप्तं। ध्रुवमक्षरमव्ययम्। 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 सर्वव्यापिनमीशानम्। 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 रुद्रं वै विश्वरूपिणम्। रुद्रं वै विश्वरूपिणम्। रुद्रं वै विश्वरूपिणम्। सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। குழப்பஞ்சிருக்கீங்களா? Kalarajan ji. Hari Om ji. सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणं। सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम्। एवं ध्यात्वा द्विजः सम्यक्। एवं ध्यात्वा द्विजः सम्यक्। एवं ध्यात्वा द्विजः सम्यक्। ततो यजनमाभरेत्। ततो यजनमारभेत् இருக்கு. கரெக்ட் கரெக்ட். ततो यजनमारभेत्। ततो यजनमारभेत्। ततो यजनमारभेत्। ततो यजनमारभेत्। ततो यजनमारभेत्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत्। நெக்ஸ்ட் ரெண்டு லைன் கிடையாது. Because it's more of purifying. குளிச்சுட்டு வந்து தான் சொல்றோம் அப்படிங்கிற ஒரு நம்பிக்கையில I think அந்த லைன் வந்து they don't chant generally. So அதனால you can put a skip for that next two lines. Okay. Prajanane. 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 Brahma tishtatu. Brahma tishtatu. Brahma tishtatu. Prajanane Brahma tishtatu. Prajanane Brahma tishtatu. Prajanane Brahma tishtatu. Padayor. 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 Vishnustishtatu. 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 Padayor Vishnustishtatu. Padayor Vishnustishtatu. Padayor Vishnustishtatu. Hastayor. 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 Harastishtatu. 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 Hastayor Harastishtatu. Hastayor Harastishtatu. Hastayor Harastishtatu. Bahyor. Bahyor ajiyanga or Bahyo. Bahyor. Bahyor. Indrastishtatu. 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 Bahyo Indrastishtatu. Bahyorindrastishtatu. Bahyorindrastishtatu. Jatare. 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 Agnistishtatu. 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 Jatare Agnistishtatu. Jatare Agnistishtatu. Jatare Agnistishtatu. Jatare Agnistishtatu. Jatare Agnistishtatu. Jatare Agnistishtatu. Hridaye Shivastishtatu. Hridaye Shivastishtatu. Hridaye Shivastishtatu. Lakshmi Sabhapati ji. हरि ओम्। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। वक्त्रे सरस्वती तिष्ठतु। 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 नासिकयो। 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 वायुस्तिष्ठतु। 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 नासिकयोर्वायुस्तिष्ठतु। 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 नयनयो। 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 चन्द्रादित्यौ। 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 नयनयोश्चन्द्रादित्यौ। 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 तिष्ठेताम्। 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 नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। नयनयोश्चन्द्रादिष्टौ तिष्ठेताम्। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। कर्णयोर्। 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 अश्विनौ तिष्ठेताम्। अश्विनौ तिष्ठेताम्। अश्विनौ तिष्ठेताम्। कर्णयोर्श्विनौ तिष्ठेताम्। कर्णयोरश्विनौ तिष्ठेताम्। कर्णयोरश्विनौ तिष्ठेताम्। कर्णयोर्श्विनौ तिष्ठेताम्। कर्णयोर्श्विनौ तिष्ठेताम्। कर्णयोर्श्विनौ तिष्ठेताम्। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। लक्ष्मी एस जी, चंद्रमौली जी. சார், ஒரே ஒரு டவுட். இந்த இது ஜட்டரே அக்னிஸ்திஷ்டது அப்படின்னு சொல்லணுமா அப்படி? அதாவது அங்க எஸ் போட்டிருக்குல, சோ ஆ வந்து we generally don't. Okay, silent. ஜட்டரே அக்னிஸ்திஷ்டது. ஓகே, யா. ஸ்ரீ வித்யா ஜி. ஹரி ஓம் ஜி. நயனயோஸ் சந்திரதித் யோ யவுக்கு மேல கோடு போட்டிருக்கு. அதே யோ. மாதிரி அஸ்வினவுக்கு மேலயும் கோடு போட்டிருக்கு. தித்யௌ. தித்யா சொன்னேனா? இல்ல, அது மேல தித்யௌ. போகணுமா அந்த இடத்துல? நான் மேல இல்ல, ஜஸ்ட் யௌ தான், அவ்வளவுதான். ஐ மீன், இது வந்து ஸ்லோகம் மாதிரி சொல்றது, சோ அதனால அது ஒரு டியூன் மாதிரி it comes. Okay G. As such there is no intonation there. புக்ல போட்டிருந்தது, அதனால ஒரு டவுட். ஓ இல்ல, There is no intonation as such. Okay ji. Namaskaram ji. Okay. मूर्ध्न्यादित्यास्तिष्ठन्तु। மூர்த்ன்யாத்யா. You call my name correct ji? Yeah, சொல்லுங்க சொல்லுங்க. मूर्धन्यादित्या तिष्ठन्तो मूर्धन्यादित्यास्तिष्ठन्तो। मूर्धन्यादित्यास्तिष्ठन्तु। मूर्धन्यार्यातिष्ठन्तो मूर्धन्यार्यातिष्ठन्तो। मूर्धन्यार्यातिष्ठन्तो। मूर्धन्यार्यातिष्ठन्तो मूर्धन्यादित्यातिष्ठन्तो। इस शिरसि शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठन्तु तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। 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 पुरतः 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 शूली तिष्ठतु। शूली तिष्ठतु। शूली तिष्ठतु। पुरतः शूली तिष्ठतु। पुरतः शूली तिष्ठतु। पुरतः शूली तिष्ठतु। पार्श्वयोः शिवा शङ्करौ तिष्ठेताम्। पार्श्वयोः पार्श्वयोः शिवा शङ्करौ शिवा शङ्करौ शिवा शङ्करौ तिष्ठेताम् तिष्ठेताम् तिष्ठेताम्। पार्श्वयोः शिवा शङ्करौ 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 तिष्ठेताम्। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु सर्वतो वायुस्तिष्ठतु। ततो बहिः। ततो बहिः ततो बहिः। सर्वतोऽग्निर्ज्वालामाला। सर्वतोऽग्निर्ज्वालामाला सर्वतोऽग्निर्ज्वालामाला। सर्वतोऽग्निर्ज्वालामाला। सर्वतोऽग्निर्ज्वालामाला सर्वतोऽग्निर्ज्वालामाला। परिवृतस्तिष्ठतु। परिवृतस्तिष्ठतु परिवृतस्तिष्ठतु। ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। तथो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। तथो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। ततो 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 बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। सर्वेष्वङ्गेषु। सर्वेष्वङ्गेषु सर्वेष्वङ्गेषु। सर्वादेवता। सर्वादेवता सर्वादेवता। यथास्थानं तिष्ठन्तु। यथास्थानं तिष्ठन्तु यथास्थानं तिष्ठन्तु। सर्वादेवता यथास्थानं तिष्ठन्तु। सर्वादेवता यथास्थानं तिष्ठन्तु। सर्वादेवता यथास्थानं तिष्ठन्तु। सर्वेष्वङ्गेषु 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 सर्वादेवता यथास्थानं तिष्ठन्तु। मां रक्षन्तु। मां रक्षन्तु मां रक्षन्तु। मां रक्षन्तु। मां रक्षन्तु मां रक्षन्तु। இங் போட்டிருக்கா க போட்டிருக்கா? மாங் இங்கு இங்கு. ஓகே, மாங் ரக்ஷந்து. இங்கு போட்டுக்கணுமா? மாங் இங் போட்டிருக்கா? ஓகே, இங்கு மாம் இங்கு போட்டுக்கோ. சான்ஸ்கிரிட்ல இம் இம் மாம் போட்டிருக்கு ஜி. இங்கு இங்கு போட்டுக்கோங்க. இங்கு போட்டுக்கோங்க. இங்கு. ஓகேப்பா. மாங் ரக்ஷந்தோ மாங் ரக்ஷந்தோ. Kalarajan ji. Next Padmavathi Seshadri ji. Ji இதுல அந்த மூர்த்தியார் தித்யா அங்க இன்னொரு இரு வருமா ஜி? இது ஒரு இரு தான். ஒரு இரு தான். மூர்த்தியா தித்யா. மூர்த்தியா ஒரு இரு தானே ஜி? ஆமா. ஓகே ஜி, thank you. G மாங்குனா என்ன ஜி அர்த்தம்? மாம் ரக்ஷத் மாங்குனா மாம் எண்ணெய். எண்ணெய். மாம்னா என்ன, மாங்குன்னு தெரியல. தெரியல, எனக்கும் தெரியல ஜி. பார்த்து சொல்றேன். பார்த்து சொல்லட்டுமா? பிரஜனனே பிரம்மா திஷ்டது. प्रजनने ब्रह्मा तिष्ठतु। प्रजनने ब्रह्मा तिष्ठतु। पादयोर्विष्णुस्तिष्ठतु। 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 हस्तयोर्हरस्तिष्ठतु। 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 बाह्योरिन्द्रौ तिष्ठतु। बाह्योरिन्द्रस्तिष्ठतु। इन्द्रस्तिष्ठतु। बाह्योरिन्द्रस्तिष्ठतु। जठरेऽग्निस्तिष्ठतु। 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 हृदये शिवस्तिष्ठतु। हृदये शिवस्तिष्ठतु। हृदये शिवस्तिष्ठतु। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। कण्ठे वसवस्तिष्ठन्तु। वक्त्रे सरस्वती तिष्ठतु। वक्त्रे सरस्वती तिष्ठतु। वक्त्रे सरस्वती तिष्ठतु। नासिकयोर्वायुस्तिष्ठतु। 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 पद्मावती जी, श्री पद्मावती। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। नयनयोश्चन्द्रादित्यौ तिष्ठेताम्। कर्णयोर्श्विनौ तिष्ठेताम्। कर्णयोर्श्विनौ तिष्ठेताम्। कर्णयोरश्विनौ तिष्ठेताम्। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। ललाटे रुद्रास्तिष्ठन्तु। मूर्ध्न्यार्दित्यास्तिष्ठन्तु। मूर्ध्न्यादित्यास्तिष्ठन्तु। मूर्ध्न्यादित्यास्तिष्ठन्तु। शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठन्तु। शिरसि महादेव तिष्ठन्तु। तिष्ठन्तु போட்டிருக்கு. तिष्ठतु। तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिरसि महादेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। शिखायां वामदेवस्तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। पृष्ठे पिनाकी तिष्ठतु। प्रेमा जी। पुरतः शूली तिष्ठतु। पुरदशूली तिष्ठतु। पुरदशूली तिष्ठतु। पार्श्वयोः शिवा शङ्करौ तिष्ठेताम्। पार्श्वयो शिवा शङ्करौ तिष्ठेताम्। पार्श्वयो शिवा शङ्करौ तिष्ठेताम्। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। सर्वतो वायुस्तिष्ठतु। ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। ततो बहिः सर्वतोऽग्निर्ज्वालामाला परिवृतस्तिष्ठतु। सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु। सर्वेष्वङ्गेषु सर्वा देवता यदा स्थानं तिष्ठन्तु। सर्वेष्वङ्गेषु सर्वा देवता यदा स्थानं तिष्ठन्तु। मां रक्षन्तु। मां रक्षन्तु। मां रक्षन्तु। Bharati ji available for chanting? Yes sir. Hari Om. Okay. அக்னிர்மே வாசிஷ். இங்க இருந்து வந்து இன்டர்நேஷன் ஸ்டார்ட்ஸ். ஓகே, இது வரைக்கும் ஈஸியா தானே இருக்கு? ஈஸியா தான் இருக்கு. ஓகே. அக்னிர்மே வாசிஷ்ருதः. அக்னிர்மே வாசிஷ்ருதः. அக்னிர்மே வாசிஷ்ருதः. வாக்ஹ்ருதயே. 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 ஹ்ருதயம் மயி. ஹ்ருதயம் மயி. ஹ்ருதயம் மயி. அஹம் அம்ருதே. அஹம் அம்ருதே. அஹம் அம்ருதே. அம்ருதம் பிரம்மணி. அம்ருதம் பிரம்மணி. அம்ருதம் பிரம்மணி. வாயுர்மே பிராணே ஸ்ருதः. வாயுர்மே பிராணே ஸ்ருதः. வாயுமே பிராணே ஸ்ருதः. பிராணோ ஹ்ருதயே. பிராணோ ஹ்ருதயே. பிராணோ ஹ்ருதயே. ஹ்ருதயம் மயி. ஹ்ருதயம் மயி. ஹ்ருதயம் மயி. அஹம் அம்ருதே. அஹம் அம்ருதே. அஹம் அம்ருதே. அம்ருதம் பிரம்மணி. அம்ருதம் பிரம்மணி. அம்ருதம் பிரம்மணி. சூர்யோ மே. சூர்யோ மே. சூர்யோ மே. चक्षुषि श्रुतः। चक्षुषि श्रुतः। चक्षुषि श्रुतः। सूर्यो मे चक्षुषि श्रुतः। सूर्यो मे चक्षुषि श्रुतः। सूर्यो मे चक्षुषि श्रुतः। चक्षुर्हृदये। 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 हृदयं मयि। हृदयं मयि। हृदयं मयि। अहममृते। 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 अमृतं ब्रह्मणि। अमृतं ब्रह्मणि। अमृतं ब्रह्मणि। राजशेखर जी। चंद्रमा मे मनसि श्रुतः। राजशेखर जी। राजशेखर सुब्रमण्यम जी। रामकृष्णन राममूर्ति जी। चंद्रमा मे मनसि श्रुतः। चंद्रमा मे मनसि श्रुतः। चंद्रमा मे मनसि श्रुतः। मनोहृदये। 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 हृदयं मयि। हृदयं मयि। हृदयं मयि। अहममृते। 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 अमृतं ब्रह्मणि। अमृतं ब्रह्मणि। अमृतं ब्रह्मणि। दिशो मे श्रोत्रे श्रुताः। दिशो मे श्रोत्रे श्रिताः। दिशो मे श्रोत्रे श्रिताः। श्रोत्रगुं हृदये। श्रोत्रगुं हृदये श्रोत्रगुं हृदये हृदयं मयि हृदयं मयि हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि आपो मे रेतसि श्रुताः आपो मे रेतसि श्रिताः आपो मे रेतसि श्रिताः रेतो हृदये रेतो हृदये रेतो हृदये हृदयं मयि हृदयं मयि हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि। रामकृष्ण जी। शरीरगुं पृथिवी मे शरीरे श्रुताः पृथिवी मे शरीरे श्रिताः पृथिवी मे शरीरे श्रिताः शरीरगुं हृदये शरीरगुं हृदये शरीरगुं हृदये हृदयं मयि हृदयं मयि हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि ओषधि वनस्पतयो मे ओषधि वनस्पतयो मे ओषधि वनस्पतयो मे लोमसुश्रुताः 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 ओषधि वनस्पतयो मे लोमसुश्रुताः ओषधि वनस्पतयो मे लोमसुश्रुताः ओषधि वनस्पतयो मे लोमसुश्रुताः लोमानि हृदये लोमानि हृदये लोमानि हृदये हृदयं मयि हृदयं मयि हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि इन्द्रो मे भले श्रुतः इन्द्रो मे बले श्रुतः इन्द्रो मे बले श्रुतः बलगुं हृदये बलगुं हृदये बलगुं हृदये हृदयं मयि हृदयं मयि हृदयं मयि अहममृते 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 अमृतं ब्रह्मणि अमृतं ब्रह्मणि अमृतं ब्रह्मणि। Sorry, time ஆயிட்டா? I didn't see the time. So next class we will continue. Next class will be on Tuesday. Next Monday class இருக்காது. Next Tuesday we will have class. Okay. இந்த போர்ஷன் ஈஸியா தானே இருக்கு, அதான் ஃபாஸ்டா போயிட்டேன். சொல்லுங்க. ஓகே, ரெக்கார்டிங் அனுப்புறேன் பாருங்க. We will do it again next week. Sir, இதுல அந்த ஹிருதயம் மயி அகம் அமிர்தே அமிர்தம் பிரம்ம அது காமனா இருக்கு எல்லா இடத்துலயும். It's a common, yeah. It's a common in the entire paragraph இப்பதான் வரும். So அதனால தான் ஃபாஸ்டா போயிட்டேன். And it's all small words, அதனால I think it was easy to எல்லாம் known words and then simple words ஃபாஸ்டா போட்டேன். அதான் ஒன்ஸ் தான் ஜி. ரீட் பண்ணேன், டபுள் டைம். சார், ஒரே ஒரு சொல்லுங்க. டவுட், ஒரே ஒரு டவுட் கேட்கலாம். சொல்லுங்க. பிருத்திவி மே ஷரீரே ஸ்ரிதா இருக்கு இல்லையா, ஸ்ருதாஹா, அதுல வந்து அதேதான். புக்ல விசர்க்கம் இல்ல. நீங்க ஸ்ரிதாஹா சொன்னீர், விசர்க்கம் இருக்கா? பிருத்திவி மே ஷரீரே ஸ்ருதாஹ, விசர்க்கம் உண்டு. ஓகே, போட்டுக்கிறேன். புக்ல இல்ல, அதனால. ஓகே, சுவாமிநாதன் G. Same doubt G. Thank you. Same டவுட்டா? Okay, so next Tuesday will meet, சரியா? ஓம் ஹரி ஓம் சாந்தி ஜி. சாந்தி சாந்தி. யதக்ஷரப்பதப்ரஷ்டம் மாத்ராஹீனம் து யத்பவேத் தத்சர்வம் க்ஷம்யதாம் தேவ நாராயண நமோ தேவநாராயணி நமோ. விசர்கபிந்து மாத்ராணி பதபாதாட்சராணி ச நியூனானி சாतिरिक्तानि समक्ष புருஷோத்தம அன்யதா சரணம் நாஸ்தி त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष महेश्वर। हरिः ओम तत्सत्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। எல்லாருக்கும் ஹாப்பி பொங்கல். ధన్యవాదం మహోదయ. என்ஜாய் பண்ணுங்க. ஹரி ஓம் சார். ஹரி ஓம். Happy Om G, Pongal. Hari Om G. Hari Om Ji, happy Pongal. Hari Om Ji, happy happy Sankranti. Happy Pongal. నమస్కారం G. Hari Om, Hari Om. Thank you. Happy Pongal G. Thank you. Happy Pongal. Thank you. Happy Pongal. Hari Om, Hari Om.